ॐ ओम। श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता एकादशोऽध्यायः विश्वरूपसन्दर्शनयोगः अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसञ्ज्ञितं यत्त्वयोक्तं वचस्ते न मोहयं विगतो मम वाप्ययो हि भूतानां श्रुतौ मया त्वत्तः कमलपद्राक्षं माहात्म्यमपि चाव्ययम् एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमा मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वरततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोधसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान्वसून् रुद्रान् नश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थं जगत्कृष्णं पश्याद्यसचराचरं मम देहे गुडाकेश यच्छान्यद्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरं सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामासपार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्याद् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृष्णं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्त्रदा ततः स विष्टो हृष्टरो माधनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभासदा अर्जुन उवाच पश्यामि देवां स्तव देव देहे ब्रह्माणमीशं कमलासनस्थम् ऋषीं स सर्वानुरगां स दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नां न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वरविश्वरूपा किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् नलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यम् त्वमस्य विश्वस्य परं निधानं त्वमव्ययस्याश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तभुताशवक्त्रम् स्वतेजसा विश्वमिदं तपन्तं ध्यावा वापृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घाविशन्ति केचिद्भीताः प्राञ्जलयो कृणन्ति स्वस्तेद्युत्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनो मरुतश्चोष्मपाश्च गन्धर्वेक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं माते बहुवत्रनेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकरालम् दृष्ट्वा लोकाः प्रव्यदिधास्तदाहम् नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यदिधान्तरात्मा धृतिं न विन्दामिशमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालान लसन्निभानि दिशो न जाने न लभे च शर्म प्रसीदेवेश जगन्निवास अमी च त्वां पुत्राः सर्वे सहैवावनिफालसङ्घैः भीष्मो द्रोणः स्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणाविशन्ति दंष्टाकरालानि च भयानकानि दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोम्बुवेगाः समुद्र में वाभिमुखा तथा तवा मी नरलोक वीरा विशंति वक्राण्य यथा प्रदीप्तं ज्वलनं पतंगाह विशंति नाशाय समृद्ध वेगाह तथैव नाशाय विशंति लोकाह स्तवापि वक्त्राणि समृद्ध वेगाः ले लिख्यसे क्रसमानस समंतात लोकान समग्रान वदनैज्वलब्धि तेजो भिरापूर्य सगस समग्रम भासस्तवो ग्राह प्रतपंति विष्णो आख्याहि मेको भवानुग्ररूपो नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि wow. लोकक्षयकृत्प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋते पित्त्वा न भविष्यन्ति सर्वे यथिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठयशो लभस्व जित्वा राज्यं समृद्धं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतां स्त्वं सपत्नान् संजय जय उवाच्रुवा वचन केशवश्य ताजलिर्वेपम ग्रीटी नमस्कृत्वा भूय एवाहृष्ण सगदम भीतभी प्रणम्य अर्जुन उवाच स्थाने ऋषि केश तव जगत्प्रवृष्यत्यनुरज्यते च रक्षां शिभीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माश ते न मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्याधिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेद्यं च परञ्च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमग्निर्वरुणः शाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते स्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुनस्तादधपृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वम् सर्वं समाप्नोषि ततोषि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्छा भासार्थमसत्कृतोसि विहारशैयासनभोजनेषु एकोधवाप्यच्युततत्समक्षं तक्षामये त्वामहमप्रमेयम् वितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वः समोऽस्त्यभ्यदिदः कुतोऽन्यो लोकत्रयेप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायम् प्रसादये त्वामहमीशमीढ्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि प्रिया देव सोढुम् अदृष्टपूर्वम् हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण च सहस्रबाहो भवविश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् हेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्ययनैर्नदानैः न च क्रियाभिर्नतपोभिरुग्रैः एवं रूपशिक्य अहं लोके द्रष्टुं त्वदन्येन पुरुप्रवीरा मा ते व्यथामा च विमूढभावो दृष्ट्वा रूपं व्यपेदभिः प्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकंरूपं दर्शयामास भूयः आश्वासयामास च भीतमेनम् भूत्वा पुनः अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दना इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्ममा देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपस न दानेन न चेज्यया शक्य दृष्टवानसि मां यथा भक्त्या सिख्यम् अहमेवं विधोऽर्जुना ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्मकृन् मत्परमो मद्भक्तः मत सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः समामेति पाण्डवा ओ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपसन्दर्शनयोगो नाम एकादशोऽध्यायः अथ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ताये